हाँ तो पंडित जी, आज आप भक्तों को किस बारे में बताएंगे और क्या उसका महत्व है, साथ साथ उसके बारे में बताइए। दुर्गा कवच जो है, मार्कंडेय जी ने कहा है कि जो दुर्गा कवच जो है बहुत ही गोपनीय है तथा मनुष्यों को सब प्रकार से रक्षा करने वाला है। दुर्गा कवच मनुष्यों को सब प्रकार से रक्षा करने वाला है। इसे दुर्गा सप्तशती पाठ के अंतर्गत दुर्गा कवच का पाठ जो है ना जरूर करना चाहिए, क्योंकि इसमें जितने भी शरीर के अंग हैं सबकी रक्षा की बात की गई है। इसलिए दुर्गा कवच पाठ होना बहुत ज़रूरी है। तो माँ दुर्गा कवच जो है ना हम श्री गणेश करते हैं। अथ देव्या कवचम। ओम श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप छंदा चामुंडा देवता अन्यासुक्त मातृ बीजम देवबंध देवतास्तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तति पाठंगत्वेन जपे विनियोगा। ओम नमश्चंडिकाय मार्कण्डेय उवाच। ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारिकं देव्यास्तु कवचं पुण्यं तच्छृणुष्मामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डे चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवम सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निनादहे मनस्तो शत्रुमध्ये गतो रणे वेशमे दुर्गमे चैव भर्याता शरणं गता। न तेषां जायते किञ्चित् शुभं रण संकटे न वदं तस्य पश्यामि शोकदुःखं भयं नहि। यस्तु भक्त्या स्मृतानूनां तेषां वृद्धे प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रिगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृखारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढ़ा सर्वाभरण भूषिता। एतेता मात्रा सर्वा सर्वयोग समन्विता नानाभरण सौभाग्या नानारत्नोपशोभिता। दृश्यन्ते रथमारूढ़ा दिव्या क्रोध समाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं। दैत्यानां देनाशाय भक्तानां भवाय च धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्तस्तु महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशनी। त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धनी प्राच्यां रक्षतु मामेन्द्री अग्निमग्निदेविता। दक्षिणेवतु वाराहे नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी। उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद् दस्ताद् वैष्णवी तथा। एवं दशदिशो रक्षे च मुण्डा सर्ववाहना जया मे जाग्रता पातु विद्या पातु पृष्ठता। अजिता मां पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे धूमामृधिन् व्यवस्थिता। मालाधारी ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यं घण्टा च नासिके। शङ्खनी चक्षुषोर्मध्ये श्रोत्रयोर्दुर्वासनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्पृष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु। तु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेदवाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वैकण्ठे नलिकां नलकूबरे स्कन्ध्यो खड्गिनी रक्षेद बाहु में वज्रधारिणी हस्त्योर्दण्डनी रक्षेद अंबिका चाङ्गलीषु च नखाञ्चुलेश्वरी रक्षेत कुक्षौ रक्षेत कुलेश्वरी स्तनौ रक्षेन महादेवी मनाशोकविनाशनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुहेश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी बिन्दवासनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलिश्री रक्षेत् पादाधस्तलवासनी नखान्तंष्ट्रा कराली च केशाञ्चोर्धवकेशनी रोमकूपेषु कौवेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान् स्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पितं च मुक्तेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला विद्या सर्वसन्देशो शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेषु तथा अहङ्कारं मनोबुद्धिं रक्षेन् मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षे नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता रक्षायणं ततस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ति पापनाशनी पद्मेकं न गच्छेत् यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत तथार्थलाभस्य विद्या सार्वकामिका यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यम् अतुलं प्रापश्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेष्व पराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रत्यो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्यस्य पराजिता जीवेद् वर्षशतं साग्रं भवमृत्यु विवर्जिता नश्यन्ति व्याध्या सर्वे लूता विस्फोटकादयः अस्थावरं जङ्गमं चैव कृत्रिम चापि दृश्यम् अभिचारिणी सर्वाणि मन्त्रयन्त्राणि भूतले गोचरा खेचरास्य जलजासोपदेशिका शाजा कुलजा माला डाकनी शाकनी तथा अंतरिक्ष चरा घोड़ा डाकन्यस्य महाबला ग्रहभूत पिशाचाक्ष यक्ष गंधर्व राक्षसा ब्रह्म राक्षस वेताला कुष्माण्डा भैरवादया नश्यन्ति दर्शनात्तस्य कवचे हृदये संस्थिते मानोन्नति भवेद् राज्ञस्तेजो वृद्धिकरं परं यस्सा वर्तते सोऽपि कीर्ति मण्डित भूतले जपेत् सप्ततिं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं दते सौशैलवनकाननं तावतिष्ठत् मेदिन्यां सन्तति पुत्र पौत्रकी देहान्ते परमं यत् सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते शिवेन सह मोदते शिवेन सह मोदते। देव्या कवचं समर्पयामि। बोलो माँ शेरा वाली की जय, बोलो जगत जननी जगदम्बा की जय।